प्राणपीडोपशान्तये नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तन्नमामि शनैश्चरम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तन्नमामि शनैश्चरम् शन्यरिष्टे तु सम्प्राप्ते शनिपूजाम् च कारयेतु शनिध्यानम् प्रवक्ष्यामि प्राणपीडोपशान्तये नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तम् नमामि शनैश्चरम् ओ अधिदेवताः प्रत्यधिदेवता सहिताय ॐ नमो भगवते शं शनैश्चराय नमः नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तम् नमामि शनैश्चरम् नीलाञ्जनसमाभासम् रविपुत्रम् यमाग्रजम् छायामार्ताण्डसम्भूतम् तम् नमामि शनैश्चरम् अधिदेवता प्रत्यधिदेवता सहिताय ॐ नमो भगवते शं शनैश्चराय नमः।